मनस्सर्वेन्द्रियाणि च खम्बादित्योतिरावः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणान् बालजारित्यारुद्रावतमः सर्वाणि च छन्दांसि नारायणानि प्रवर्तन्ते नारायणात् प्रवर्तन्ते नारायणे प्रलीयन्ते एतद्रिवेदशिरोयोधीये ॐ अनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः चक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विधिश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदकं सर्वं यद्भूतं यच्चर्व्यं निष्कळं द्वारञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः तद्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति एतद्यजुर्वेदशिरोयोधीते ओम जगन्नेभ्याहरेत् नमः इति पश्चात् नारायणायेत्युपरिष्टात् ओम इत्येकाक्षरम् नमः इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो वै नारायणस्याष्टाक्षरं पदमध्येति अनवब्रुवः सर्वमायुरेति विन्दते प्राजापत्यं राजस्फोषङ्गौपद्यं तदामृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति एवं वेद एतत्सामवेदशिरोयोधीते प्रव्ययानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति अनेकधा समभरत्तले ततोमिति यमुक्त्वा मुच्यते योगी जन्मसंसारबन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकङ्गविश्वरि अनिलं पदं पुण्डरीकं विज्ञानघनं तस्मात् ब्रह्मण्यो देवकीपुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणम् आरणरूपणकारपरब्रह्मो एतत् सर्वधिरायोधीते राजधीयानो आर्तिर्गं भावन्नाशयति सायमधीयानो दिवदकृतं भावन्नाशयति सायं प्रातरधीयानः पापो पापो भवति माध्यन्दिनमादित्याभिर्भोधीयानः पञ्चपादकोपपादकात् प्रमुच्यते सर्ववेदपादायनपुण्यं लभते नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति एवं वेद इत्युपनिषत् सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तमाभिद्विषावहै ॐ शान्तिः शान्तिः शान्तिः।